सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। तपश्शक्तिः पण्डितस्य। पूर्वं यवनानां प्राबल्यं यदा आसीत् तदा प्रवृत्ता घटना एषा। यवनाः अचिन्तयन्, जनैः काश्यां विश्वेश्वरः भक्त्या सेव्यते, अतः विश्वेश्वरमन्दिरस्य नाशः यदि क्रियेत तर्हि आर्यधर्मस्य ध्वंसः सुकरः स्यात् इति। अतः ते सर्वे सम्भूय विश्वेश्वरमन्दिरस्य ध्वंसं कृतवन्तः। हिन्दवः एतत् पश्यन्तः अपि असहायकतया तूष्णीं स्थितवन्तः। एतस्य परिणामतः तस्मिन् वर्षे तत्परिसरे क्षामः समुत्पन्नः। भगवतः क्रोधस्य एव फलम् एतत् इति जनाः अवदन्। तस्मिन् काले नारायणभट्टः नाम तेजस्सम्पन्नः महात्मा आसीत्। तस्य कोपं वर्धयितुं तम् अपमानयितुं च इच्छन्तः केचन यवनाः तत्समीपं गत्वा पृष्टवन्तः, महोदय, एतस्य क्षामस्य कारणं किम् इति। भगवतः विश्वेश्वरस्य कोपः एव अत्र कारणं, नारायणभट्टः अवदत्। पुनः वृष्टिः प्राप्तव्या चेत् किं करणीयम्? किं भवान् वृष्टिं कारयितुं शक्नुयात्? भगवतः मन्दिरस्य उच्छेदः एव क्षामस्य कारणम्। यदि भगवतः मन्दिरस्य निर्माणं क्रियेत तर्हि वृष्टिः पुनः अवश्यं भवेत्। मन्दिरे निर्मिते अपि यदि वृष्टिः न भवेत् तर्हि मन्दिरनिर्माणं यदि क्रियेत तर्हि वृष्टिः अवश्यं भवेत् एव, सविश्वासम् अवदत् नारायणभट्टः। यदि न भवेत् तर्हि इति पुनः अपृच्छन् यवनाः। यदि तथा स्यात् तर्हि अहं भवतां मतम् अवलम्बेया। एतादृशेन कथनेन अलम्। यदि शक्तिः स्यात् तर्हि स्वप्रभावेण आदौ वृष्टिः आनीयताम्, तदनन्तरमेव वयं मन्दिरं निर्मास्यामः। क्षणं विचिन्त्य नारायणभट्टः ओम् इति उक्त्वा भगवन्तं स्मरन् प्रायोपवेशनव्रतम् आरब्धवान्। तत्प्रभावेण तस्मिन्नेव दिने सुवृष्टिः जाता। महत् आश्चर्यम् अनुभवन्तः यवनाः विश्वेश्वराय मन्दिरं निर्मितवन्तः। एतदनन्तरं श्रीमान् नारायणभट्टः जगद्गुरुः इति ख्यातिं प्राप्तवान्। तद्वंशजाः विद्वांसः अद्यापि काश्याम् अग्रपूजां प्राप्तवन्ति।